नियतिकृत नियमरहितां लादैकमयीमनन्य परतन्त्रां नवरसरुचिरां निर्मितिमा दधति भारती कवेर्जयति। काव्य प्रकाशे अर्थालंकार प्रकरणे विरोधालंकारः प्रतिपाद्यते। तत्र विरोधालंकारस्य लक्षणं भेदाश्च गतदिने विचारिताः। तत्रैव विरोधालंकारस्य यः प्रथमः भेदः वर्तते जातेः जात्या विरोधः, स अभिनव नलिनी इत्यादि पद्ये प्रदर्शितः। एवं जातेः गुणेन यः विरोधः तस्य प्रतिपादनं गिरयोप्यनुन्नतियुजः इति पद्ये प्रतिपादितम्। अत्र गिरिरूपे धर्मिणी गिरित्वजाति ही वर्तते। तत्र उच्चतायाः अभावः गुणः अस्ति। तो यत्र गिरित्वं भवति तत्र उच्चतायाः अभावः, उन्नतेः अभावः लोकविरुद्धः वर्तते। एवं गिरित्वजातेः उच्चतायाः अभावरूपेण गुणेन ऐकाधिकरण्यरूपः सामानाधिकरण्यरूपः विरोधः वर्तते। एवं गतदिने प्रतिपादितम्। भाष्यकारमते जातेः क्रियायाश्च यः भिन्नः पदार्थः तस्य एवं च जातेः क्रियायाः द्रव्यात् च यः भिन्नः पदार्थः तस्य गुणत्वं स्वीकृतं वर्तते। अतः भाष्यकारमते उन्नततायाः अभावः अपि गुणः अस्ति। अग्रे जातेः क्रियया सह विरोधः उदाह्रियते। येषां कंठपरिग्रह प्रणयितां संप्राप्य धाराधरः तीक्ष्णः सोऽप्यनुरज्यते च कमपि स्नेहं पराप्नोति च तेषां संगरसंगसक्तमनसां राज्ञां त्वया भूपते पांशूनां पटलैः प्रसाधन विधिः निर्वर्त्यते कौतुकम्। अत्र वर्णितं वर्तते यत् कश्चित् राजा अस्ति, तस्य प्रशंसा विधीयते। प्रशंसकः राजानं वदति, हे भूपते, हे राजन,
तव धाराधरः, धाराधर शब्दस्य अत्र अर्थः वर्तते खड्गः, असिः। तव धाराधरः यः खड्गः अस्ति स तीक्ष्णः वर्तते। तीक्ष्णः अस्ति, दारुणः वर्तते। स तीक्ष्णः धाराधरः अनुरज्यते, अनुरक्तः भवति। एवं कमपि स्नेहं प्राप्नोति। कदा? यदा धाराधरः खड्गः कंठपरिग्रह प्रणयितां प्राप्नोति। शत्रवः ये सन्ति तेषां कंठस्य ग्रहणं करोति, अर्थात कंठे यदा निपतति तदा तव तीक्ष्णः धाराधरः खड्गः अनुरज्यते, रक्तवर्णः भवति इति वास्तवः अर्थः वर्तते। एवं च कमपि स्नेहं प्राप्नोति, रक्ते स्निग्धता भवति, अतः रक्त रंजितः सन् धाराधरः स्निग्धः भवति इति वास्तवः अर्थः। अत्र धाराधरः वर्तते खड्गः। तो धाराधर शब्दस्य संकेतितः अर्थः अस्ति खड्गत्व जातिः। यतो हि धाराधर इति कथनेन नाना खड्ग व्यक्तीनां पर्यन्ते बोधः भवति। अत्र खड्गस्य अनुरागेन अनुराग प्राप्तिः खड्गस्य या वर्तते, एवं स्नेह प्राप्तिः या वर्तते सा विरुद्धा वर्तते। अत्र अनुराग शब्दस्य प्रथमः अर्थः यदि गृह्यते अनुरागः प्रेम, तव तीक्ष्णः खड्गः दारुणः यः कठोरः भयानकः खड्गः सोपि अनुरागवान् भवति, अनुरक्तः भवति। एवं स्नेहं प्राप्नोति, सौहार्द्रं प्राप्नोति। अत्र खड्गेन अनुरागस्य प्राप्तिः स्नेहस्य प्राप्तिश्च विरुद्धा वर्तते। खड्गः रतिं क्वचित् न प्राप्नोति, रतिरूपम् अनुरागं न प्राप्नोति। एवं च सौहार्दरूपं स्नेहं न प्राप्नोति। एवं खड्गे खड्गत्व जातिः अस्ति। एवं च तत्र रतिरूपानुराग प्राप्ति क्रिया वर्णिता अस्ति। एवं सौहार्द रूप स्नेह प्राप्ति रूपा क्रिया वर्णिता वर्तते। तो यत्र खड्गत्वं तत्र रतिरूपानुराग प्राप्तिः एवं च सौहार्द रूप स्नेह प्राप्तिः
विरुद्धा भवति। खड्गे कदाचिदपि रतिमत्वं न भवति। एवं च सौहार्द प्राप्ति न संभवति। अतः खड्गत्व जातेः रतिरूपानुराग प्राप्ति क्रियया सौहार्द रूप स्नेह प्राप्ति क्रियया विरोधः पूर्वं प्रतीयते। किंतु अनुराग शब्दस्य अर्थः अनुरज्यते इति पदस्य अर्थः रक्तवर्णः भवति। रुधिर संपर्केन रक्तवर्णः भवति इति अर्थः क्रियते। एवं च स्नेहं प्राप्नोति रक्तनिष्ठः जः स्नेहः चिक्कणताजा वर्तते तत्संपर्केन खड्गः अपि स्नेहवान् अर्थात चिक्कणः भवति इति अर्थान्तरम् अनुरज्यते इति पदस्य स्नेह पदस्य च अर्थान्तरं क्रियते तदा विरोधः निवर्तते। एवं अत्र खड्गत्व जातेः रतिरूपानुराग प्राप्ति क्रियया सौहार्द रूप स्नेह प्राप्ति क्रियया विरोधः अस्ति। तर्हि जात्या जातेः अत्र क्रियया विरोधः उदाहृतः भवति। अत्र वर्णितम् अस्ति हे भूपते येषां तव शत्रूणां कंठपरिग्रह प्रणयितां। कंठग्रह इति सब परिग्रह शब्देन प्रेमणा आलिंगनम् अपि भवति एवं कंठ संयोगः अपि भवति। कंठग्रहे प्रणयितां संप्राप्य तव तीक्ष्णः धाराधरः खड्गः यः वर्तते सः तीक्ष्णः अपि खड्गः अनुरज्यते कमपि अनिर्वचनीयं स्नेहम् अपि प्राप्नोति च। तजेषां कंठग्रह परिग्रह प्रणयितां प्राप्य तव तीक्ष्णः धाराधरः अनुरक्तः भवति स्नेहं प्राप्नोति च। तेषाम् एव राज्ञां त्वया प्रसाधन विधिः निर्वर्त्यते। केषां तु संगर संगशक्त मनसां संगरस्य युद्धस्य संगे संयोगे आसक्तं भवति मनः येषां तेषां राज्ञां प्रसाधन विधिः त्वया निर्वर्त्यते त्वया विधीयते। तेषाम् अलंकरणं विधीयते। कथं तपांशूनां पटलैः धूलीनां पटलैः धूलिसमूहैः प्रसाधनं क्रियते। धूलिपटलः यः वर्तते तो धूलिपटलैः प्रसाधनं न संभवति। धूलिधूसरितः कश्चन अप्रसादितः भवति। किंतु अयं राजा तेषां राज्ञां प्रसाधनम् अलंकरणं पांशूनां पटलैः करोति पांशुसमूहैः करोति। यत्र पांशुत्वं भवति तत्र प्रसाधन करणत्वं न संभवति। पांशुभिः प्रसाधनं न संभवति।
अत्र पांशु शब्दः धूलिवाचकत्वेन अत्र पांशुत्व जातेः बोधकः। तब पांशुत्व जातेः प्रसाधन विधि रूपेण क्रियापदार्थेन सह विरोधः अस्ति। यत्र पांशुत्वं तत्र प्रसाधन विधिः न लोक प्रसिद्धः, अतः विरोधः प्रतीयते पूर्वम्। तो पांशुत्व जातेः प्रसाधन विधि रूपया क्रियया अत्र विरोधः अस्ति। किंतु यदा अस्य अर्थान्तरं क्रियते प्रसाधन विधि नाम प्रकृष्टः साधन विधि अस्ति, अर्थात तव खड्गः यदा शत्रूणां शिरांसि छिन्नति तदा तानि शिरांसि भूमौ निपतन्ति, भूमौ पांशवः सन्ति। तो पांशुभिः धूलिभिः ते संयुक्ताः भवन्ति। तो प्रसाधन विधि नाम पांशूनां पटलैः प्रकृष्टं तेषां साधनं वर्तते, अर्थात पांशुपटलैः संयोग विधि साध्यते। तव धाराधरः शिरांसि छित्त्वा भूमौ पातयति, एवं च तानि शिरांसि धूलिपटलैः संयुक्तानि भवन्ति। एवं भवान् पांशूनां पटलैः प्रसाधन विधिः इति भवता क्रियते इति निर्वर्त्यते इति कौतुकम् अस्ति। एवं अत्र आपाततः प्रतीयमानः यः पूर्वः अर्थः तम अर्थं गृहीत्वा विरोधः प्रतीयते। तीक्ष्णः धाराधरः अनुरागवान् भवति, प्रेमवान् भवति। एवं च मित्रं यथा सौहार्दवान् भवति, सौहार्दं प्राप्नोति मित्रे, तथैव अयं तीक्ष्णः खड्गः सौहार्दं प्राप्नोति। तो अत्र खड्गेन अनुराग प्राप्ति रूपा क्रिया एवं च स्नेह प्राप्ति रूपा क्रिया या वर्तते सा विरुद्धा भवति। तो खड्गत्व जातेः एवं अनुराग प्राप्ति रूपायाः क्रियायाः स्नेह प्राप्ति रूपायाः क्रियायाश्च विरोधः, किंतु अर्थांतरे कृते विरोधः निवर्तते। एवमेव अस्य पद्यस्य उत्तरार्धे पांशूनां पटलैः प्रसाधन विधि क्रियते। तो यत्र पांशुत्वं भवति तत्र प्रसाधन रूपा क्रिया न संभवति इति विरोधः प्रतीयते। एवं अत्र पांशुत्व जातेः प्रसाधन क्रियया खड्गत्व जातेः अनुराग प्राप्ति क्रियया सौहार्द प्राप्ति क्रियया च विरोधः वर्णितः अस्ति। अतः जातेः क्रियया विरोधस्य इदम् उदाहरणं भवति। पूर्वमपि प्रतिपादितं वर्तते यत् विरोधः आपाततः प्रतीयते, उपरि उपरि प्रतीयते, किंतु पर्यन्ते विरोधस्य निवृत्तिः भवति। एवं जातेः क्रियया विरोधः यत्र उदाहरितः।
पुनः अग्रिमं पद्यं वर्तते यत्र जातेः द्रव्येन सह विरोधः उदाहृतः अस्ति। सृजति जगत इदम् अवति च संहरति च हेलयैव यो नियतम् अवसरवस्तः सफरो जनार्दनः सोऽपि चित्रमिदम्। कालः सर्वम् अपि साधयति। अत्र वर्ण्यते यः जनार्दनः भगवान् विष्णुः नियतं निश्चयेन हेलया एव स्वलीलया एव अनायासेनैव इदं जगत् सृजति रचयति अवति रक्षति एवं संहरति च एवं परब्रह्मस्वरूपः यः जनार्दनः वर्तते सोऽपि जनार्दनः अवसरवशात् समयवशात् प्रयोजनवशात् शफरः भवति मत्स्यः भवति। शफर शब्दः मत्स्यस्य मीनस्य बोधकः वर्तते। तत् जनार्दनः शफरः भवति। तो जनार्दने अत्र सफरत्वं मत्स्यत्वं प्रतिपादितं वर्तते। जनार्दन शब्दः एक व्यक्तिवाचकः। जनार्दन शब्देन बोध्यः यः अर्थः एकः द्रव्यरूपः वर्तते। स द्रव्यरूपः अर्थः अत्र जनार्दन पदार्थः ईश्वरः अस्ति। स ईश्वरः न्यायमतेन एकः वर्तते। स वस्तुतः शरीररहितः अस्ति, किन्तु शरीरं कदाचित् गृह्णाति। शफरादि शरीरं वराहादि शरीरं गृह्णाति, किन्तु जनार्दन पदवाच्यः अत्र यः ईश्वरः सोऽपि आत्मा वर्तते। अतः द्रव्यम् अस्ति। तस्मिन् द्रव्ये सफरत्वजातेः विरोधः अस्ति। सफर शब्दः नानामत्स्यबोधकत्वेन सफरत्वजातेः बोधकः सफरत्वजातिः एव सफर शब्दस्य प्रवृत्ति निमित्तं वर्तते। तो जनार्दन रूपे द्रव्ये अर्थात ईश्वर रूपे द्रव्ये अत्र सफरत्व जाति न संभवति लोक दृष्ट्या। अतः तत्र पूर्वं विरोधः प्रतीयते, किन्तु यदा पुराणादि अनुसंधीयते ज्ञायते पठ्यते तदा पुराणादि अनुसंधानात् पुराणादीनां प्रामाण्येन तत्र मत्स्य शरीर ग्रहणं संभवति। अतः मत्स्य शरीर ग्रहणात् तत्र मत्स्यत्वं सफरत्व जातिः आरोपिता वर्तते। तर्हि पुराण रूप प्रमाण पर्यालोचनेन स विरोधः निवर्तते। आपाततः तु पूर्वं प्रतीयते जनार्दने शरीर रहिते जनार्दने शरीर रहिते जनार्दन रूपे द्रव्ये सफरत्व जातिः कथं संभवति। सफरत्व जातेः
जनार्दन रूपे द्रव्ये कथम संभावना भवति। जनार्दन रूप द्रव्य निरूपिता वृत्तिता सफरत्व जातौ कथम संभवति, अर्थात कथमपि न संभवति इति पूर्वम् उक्तम्। यतो हि यत्र शरीरं भवति तत्रैव सफरत्वं संभवति। एवं अत्र सफरत्व जातेः जनार्दन रूपेण द्रव्येण विरोधः आपाततः प्रतीयते, किंतु मत्स्य शरीर ग्रहणस्य पुराण प्रसिद्धत्वेन तच्छरीर द्वारा जनार्दन पदवाच्ये ईश्वर रूपे द्रव्येपि शरीरत्वं संभवति, आरोपितं शरीरत्वं संभवति। अत्र टीकाकाराः लिखन्ति यत् जनार्दन पदं च अशरीरेश्वर आत्मपरम्। अशरीरः ईश्वर पदवाच्यः यः आत्मा वर्तते तत्परं वर्तते। यदि शरीर भेदेन तत्रापि ईश्वरे भेदः कल्प्यते तदा तु जनार्दनत्वं जातिः स्यात्। यतो हि जनार्दनत्वं मत्स्यादि शरीरेपि स्यात् तन्नानावतार ग्रहणात् जनार्दनत्वं अनेक व्यक्ति वृत्ति भवति तजनार्दनत्व जाति स्यात्। तो यदि जनार्दनत्व जाति स्वीक्रियते तदा तु अत्र जातेः जात्या विरोधः भवति, तर्हि मूलग्रन्थः विरुद्धः भवति। तस्मात् कारणात् अत्र जनार्दन पदेन अशरीरः आत्मा ईश्वर पदवाच्यः आत्मा ग्राह्यः तदेव तस्य द्रव्यत्वं संभवति। तो जातेः द्रव्येन सह विरोधः अत्र संगच्छते। एवं जातेः जात्या विरोधः, जातेः गुणेन विरोधः, जातेः क्रियया विरोधः, जातेः द्रव्येन विरोधः इति जाति विरोध प्रयुक्ताः विरोधालंकारस्य चत्वारः भेदाः उदाहृताः भवन्ति। अग्रे पुनः दीयते गुणस्य गुणेन विरोधः प्रतिपाद्यते। अत्र सततं मुसलासक्ताः बहुतर गृह कर्म घटनया नृपते द्विजपत्नीनां कठिनाः सति भवति कराः सरोज सुकुमाराः। अत्र कश्चन स्वाश्रय प्रदातारं राजानं स्तौति स्तुतिकर्ता यत्र कश्चन द्विजः वर्तते कश्चन ब्राह्मणः वर्तते स वदति हे नृपते हे राजन् तव दानशौण्डतायाः विषये वयं कथं किं वर्णयामः। एतावता एव भवान् जानातु यत् मम दानशीलता दानशौण्डता कीदृशी वर्तते। यतो हि द्विजपत्नीनां ब्राह्मणपत्नीनां ब्राह्मणीनां कठिनाः ये कराः सन्ति, कठिनाः ये कठोराः ये हस्ताः सन्ति, ते सरोज सुकुमाराः जाताः कमलवत् सुकुमाराः मृदवः
जाताः कदा तत्त्वयि भवति सति भवति भवादृशे दानशौण्डे अस्मिन् राज्ये सति विद्यमाने सति पूर्वं कराः कीदृशाः आसन् तो सततं मुसलाशक्ताः मुसलेषु ते आसक्ताः आसन् मुसलः अयोमुखः लौहमुखः एकः काष्ठविशेषः यत्र द्येन मुसलेन उलूखले धान्यादि तुषरहितं क्रियते तो द्विजपत्न्यः याः पूर्वम् आसन् तेषां गृहे धान्यानि आसन् तेषां निस्तुषीकरणाय तत्र करैः मुसलासङ्गः आसीत् ते स्वहस्तैः मुसलाघातेन धान्यादि निस्तुषीकुर्वन्ति स्म तो मुसलासक्तत्वेन तासां द्विजपत्नीनां कराः कठिनाः आसन् किंच बहुतराणि भवन्ति यानि गृहकर्माणि तेषां गृहकर्मणां घटनया रचनया अपि लेपनादिकरणेन कराः करतलाः वा कठोराः आसन् किन्तु त्वयि सति यदा भवान् जातः तदा द्विजपत्नीनां सततं मुसलासक्ताः एवं बहुतर गृह कर्म घटनया कठिनाः ये कराः आसन् ते सरोज सुकुमाराः भवन्ति अत्र कर रूपे एकस्मिन् धर्मिणि कर रूपेषु धर्मिषु कठिनत्वगुणस्य सुकुमारत्वगुणस्य च विरोधः वर्तते कठिनत्वं नाम स्पर्शविशेषः सुकुमारत्वं नाम अपि स्पर्शविशेषः तो द्वौ विरोधिनौ स्पर्शौ अत्र गुणरूपौ स्तः अतः कररूपे एकस्मिन्नधिकरणे कठिनत्वगुणस्य कठोरत्वगुणस्य सुकुमारत्वगुणस्य च विरोधः अत्र आभासते किन्तु कालभेदेन स विरोधः परिह्रियते तत्र तात्पर्यं भवति यदा भवान् न आसीत् तदा द्विजाः दरिद्राः आसन् भिक्षाटनं विधाय यत्किञ्चित् धान्यादि आनयन्ति स्म अतः तेषां धान्यादीनां निस्तुषीकरणाय मुसलाघातेन तत्र करेषु कठोरतायासीत् एवं च लेपनादि गृहलेपनादि गोमयेन लेपनादि रूप कर्मणा अपि काठिन्यं तत्र आसीत् किन्तु यदा भवान् सत्तां प्राप्तवान् तदा एतद्धनं द्विजेभ्यः दत्तं यत्ताः आढ्याः जाताः धनिकाः जाताः ते द्विजाः एवं च तासां पत्न्यः अपि आढ्याः जाताः द्विजानां गृहे
इदानीं बहवः परिचारकाः बहवः सेवकाः नियुक्ताः अतः द्विजपत्न्यः याः सन्ति ताः इदानीं गृहकर्म न कुर्वन्ति ताः तु स्वामिन्यः जाताः अतः तेषां करेषु सौकुमार्यम् आगतम् पूर्वं तु काठिन्यम् आसीत् एवं कालविरोधात् कालभेदात् अत्र विरोधः परिहृतः भवति। एकस्मिन् एव कररूपे पदार्थे कठिनत्वम् अपि संभवति एवं च सुकुमारत्वम् अपि संभवति किन्तु योगपद्येन न संभवति। अतः कालभेदः यत्र वर्तते तस्मात् कारणात् विरोधः निवर्तते। भवतः दानवशात् स्वयं गृह व्यापारात् एताः निवृत्ताः जाताः स्वामिन्यः जाताः एवं राजा यत्र प्रशंसति। एवं कठिनत्वगुणस्य सुकुमारत्वगुणस्य च अत्र विरोधः वर्तते स विरोधः कालभेदेन निवर्तते। अतः गुणेन गुणस्य विरोधः यः वर्तते तस्य उदाहरणम् इदं पद्यं भवति। पुनः अग्रे गुणस्य क्रियया सह विरोधः उदाह्रियते। पेशलमपि खलवचनं दहतितरां मानसं सतत्वविदां परुषमपि सुजनवाक्यं मलयजरसवत् प्रमोदयति। अत्र उच्यते खलवचनं यत् भवति पेशलं कोमलमपि खलस्य वचनं दुष्टस्य वचनं मानसम् अतितरां दहति दाहं जनयति। कोमलम् अपि दुष्टवचनं पीडयति दहति तरां मानसम्। मूर्खाणां मानसं तु न दहति। मूर्खाः ये भवन्ति ते खलवचनं कोमलं प्रियं खलवचनं श्रुत्वा प्रसीदन्ति कि अयं तु मां प्रशंसति अयं मम हितं वदति। तो केषां मानसं तर्हि उच्यते सतत्वविदां। ये सतत्वं तत्वं ये जानन्ति तेषां तत्वविदां यथार्थज्ञानिनां मानसं दहति पेशलमपि खलवचनम्। अत्र सतत्व शब्दः यः वर्तते स पर्यायः वर्तते तत्व शब्दस्य। तत्व सतत्व शब्दौ अत्र पर्यायौ भवतः यथा गोत्र सगोत्र शब्दः अपि पर्यायत्वेन प्रयुज्यते। तो सतत्वविदां तत्वज्ञानां मानसं पेशलमपि खलवचनं दहति। अत्र खलवचने कोमलत्वं वर्तते। तो यः कोमलः पदार्थः भवति स दाहं न जनयति पीडां न जनयति। यथा कोमलः पदार्थः तूलः भवति तूले शयनेन तूलसेवनेन दाहसदृशं दुःखं दाहसदृशी पीडा न भवति। एवं अत्र पेशलत्वरूपः यः गुणः कोमलत्वरूपः यः गुणः तस्य दाहक्रियया
विरोधः अत्र प्रतीयते, आपाततः पूर्वं विरोधः प्रतीयते, किंतु यदा दहति इति पदस्य संतापरूपः अर्थः क्रियते तदा स विरोधः परिहृतः भवति, अर्थात तत्त्वज्ञाः जानन्ति कि कोमलवचनम् एतद् यत् वर्तते तत् पर्यन्ते अहितकरम् एव अस्ति। एवं सुजनवाक्यं यत् भवति परुषम् अपि भवति सज्जनस्य यदा वाक्यं, कठोरम् अपि सज्जनस्य वाक्यं प्रमोदयति, आनन्दं जनयति। मलयज रसवत्, मलयजः मलयजपदेन अत्र चन्दनं गृह्यते, तु चन्दनस्य रसः मलयजस्य रसः यथा लेपेन पर्यन्ते आनन्दं जनयति, तो परुषम् अपि सुजनवाक्यं मलयजरसवत् प्रमोदयति। अत्र सुजनवाक्ये परुषत्वनामकः कठोरत्वनामकः अत्र गुणः वर्तते, किन्तु स कठोरत्वरूप गुणः यत्र भवति तत्र प्रमोदनक्रियायाः विरोधः सामान्येन आपाततः प्रतीयते। कठोरत्वगुणः यत्र कठोरत्वगुणवान् पदार्थः हर्षं न जनयति, प्रमोदं न जनयति, किन्तु एकस्मिन्नत्र पदार्थे सुजनवाक्यरूपे अधिकरणे परुषत्व रूपस्य कठोरत्वरूपस्य गुणस्य एवं हर्षजनन क्रियायाश्च विरोधः प्रतीयते। अत्र वस्तुतः कोमलत्वं गुणः खलवचने नास्ति। अत्र गुणः गुणे न तिष्ठति इति न्यायादिमतिः वर्तते। तो खलवचनं शब्दः वर्तते, तो शब्दरूपे गुणे कठोरत्वरूपः गुणः न स्थातुं शक्नोति, एवं सुजनवाक्यरूपे गुणे कठोरत्वरूपगुणः स्थातुं न शक्नोति। अर्थात खलवचन रूपे शब्दे कोमलत्वरूपः मृदुत्वरूपः गुणः न भवति वस्तुतः, एवं सुजनवाक्यरूपे शब्दे कठोरत्वरूपः गुणः न भवति। गुणः हि द्रव्याश्रितः भवति, न तु गुणाश्रितः। अतः यत्र लक्षणा आश्रीयते पेशल शब्दस्य लक्षणया अर्थः क्रियते सुश्रव्यं खलवचनम्। सुश्रव्यं यत् खलवचनं भवति तत् पीडां जनयति, दहति अर्थात पीडां जनयति। तो सुश्रव्यता यत्र लक्ष्यार्थः वर्तते पेशल शब्दस्य, तो अयम् अर्थः यदा गृह्यते तदा तु खलवचने कठोरत्व गुणः नास्ति, सुश्रव्यत्वं नाम वर्तते तत्र, अतः विरोधः निवर्तते। एवं परुष शब्दे न लक्षणया यत्र दुःश्रवत्वं दुःश्रव्यत्वं बोध्यते, कठोरवचनं यत् भवति यत् सुजनवाक्यं यद् भवति तत् श्रवणे कष्टजनकं भवति, परिणामे तु हितं करोति। एवं च खलवचनं प्रारंभे श्रवणे सुखं जनयति, पर्यन्ते च दुःखं जनयति इति अर्थः अन्ते पर्यवस्यति। एवं पेशल शब्दस्य कोमलत्व गुणरूपः अर्थः यदि गृह्यते तदा विरोधः भवति।
परुष शब्दस्य कठोरत्व गुणरूपः अर्थः यदा गृह्यते तदा विरोधः भवति। अतः अत्र गुणस्य क्रिययाशः विरोधः उदाहृतः। कोमलत्व गुणस्य दाह क्रियया एवं च कठोरत्व गुणस्य हर्षजनन क्रियया विरोधः वर्तते इति उदाहृतं भवति। अग्रे गुणस्य द्रव्येन सह विरोधः वर्तते। तस्य उदाहरणं दीयते क्रौञ्चाद्रिरुद्दाम दृशदृढोऽसौ यन्मार्गणा नरगलशातपाते नवाम्भोजदलाभिजातः स भार्गवः सत्यमपूर्वसर्गः। सत्यं वर्तते यत् सः भार्गवः भृगुवंशजः परशुरामः अपूर्वः सर्गः वर्तते। अनुपमः अद्भुतः सृष्टिः अद्भुतः सर्गः अद्भुता सृष्टिः वर्तते। स भार्गवः स भार्गवः कीदृशः वर्तते तस्य वर्णनं क्रियते यन्मार्गणा नरगलशातपाते। यस्य भार्गवस्य मार्गणानां बाणानां मार्गन शब्दः यत्र बाणस्य बोधकः वर्तते तो यस्य बाणानां अनर्गलः अनियंत्रितः निरन्तरः यः वर्तते शातः तीक्ष्णः पातः तस्मिन् सति यः क्रौञ्चाद्रिः वर्तते क्रौञ्च नामकः पर्वतः यः उद्दाम दृशत् दृढः अस्ति तत्र दृशदः सन्ति प्रस्तराः सन्ति तैः प्रस्तरैः दृढः वर्तते अतीव कठोरः वर्तते क्रौञ्च नामकः पर्वतः स उद्दाम दृशत् दृढः उद्दामाः दामरहिताः बन्धनरहिताः अर्थात् महत्यः यत्र सन्ति दृशदः ताभिः महतीभिः दृशद्भिः दृढः यः वर्तते कठोरः क्रौञ्च नामकः पर्वतः असौ परशुरामस्य अनर्गलबाणपातेन कमलवत् कोमलः जातः अम्भोजदलाभिजातः अम्भोजस्य कमलस्य यत् वर्तते दलं तद्दलवत् अभिजातः कोमलः जातः। तत्र पुराणादौ प्रसिद्धं वर्तते यत् परशुरामः स्वबाणैः क्रौञ्च नामकं पर्वतं भिन्नवान्। बाणानाम् एतावन्तः तीक्ष्णाः निपाताः जाताः तीक्ष्णानां बाणानाम् एतावान् प्रहारः जातः यत् यः क्रौञ्च पर्वतः महतीभिः दृशद्भिः महद्भिः प्रस्तरैः अतीव कठोरः आसीत् दृढः आसीत् स बाणाघातेन चूर्णीकृतः सन् तथा जातः यथा स्पर्शे कमलदलं कोमलं भवति तो अम्भोजदलाभिजातः। अत्र क्रौञ्चाद्रौ क्रौञ्च पर्वते दृढत्वं गुणः वर्तते कठोरत्वं नाम गुणः वर्तते।
एवं च तत्र अम्भोजदलाभिजातत्वं वर्णितम् कोमलत्वगुणः तत्र अत्र प्रतिपादितः वर्तते। तो क्रौंच नाम के पर्वते कठोरत्वम एव संभवति न तु कोमलत्व गुणः संभवति। कमलदलवत् कोमलत्व गुणः तत्र न संभवति। क्रौंच शब्दः अत्र एकस्य पर्वत विशेषस्य वाचकः। तो क्रौंच पदेन यत्र क्रौंच नामकः पर्वतः उच्यते, एकः एव पर्वतः, स पर्वतः वर्तते द्रव्यं वर्तते। एक व्यक्तिवाचिनः एक व्यक्तिबोधकाः शब्दाः द्रव्यवाचक पदेन व्यवह्रियन्ते। अतः क्रौंच पर्वतः यत्र वर्तते द्रव्यं, तो क्रौंच नाम्नी द्रव्य पर्वत रूपे द्रव्ये कोमलत्व गुणस्य विरोधः वर्तते। यतो हि तत्र कठोरत्वं संभवति न तु कोमलत्वम्। एवं अत्र कोमलत्व गुणस्य क्रौंचाद्रि रूपेण द्रव्येन सह विरोधः प्रतीयते। अयं विरोधः आपाततः एव वर्तते, उपरि उपरि एव भासते। तत्र भार्गवस्य महिम्ना अयं विरोधः परिहृतः भवति। परशुरामस्य एतादृशः महिमा वर्तते यद् वशात् बाणप्रहारेण जर्जरीकृतः अतीव कोमलः स पर्वतः जातः। तो भार्गव महिम्ना तत्र कोमलत्वम् अम्भोजदलवत् कोमलत्वं संभवति इति विरोधस्य परिहारः। पूर्वं तु कोमलत्वगुणस्य क्रौंचाद्रि रूपेण द्रव्येण सह विरोधः प्रतीयते। एवं अत्र गुणस्य द्रव्येण सह यः विरोधः स विरोधः अत्र उदाहृतः भवति। अग्रे एवं गुणस्य गुणेन विरोधः, गुणस्य क्रियया विरोधः, गुणस्य द्रव्येन च विरोधः उदाहृतः। एवं सप्त विरोधाः उदाहृताः। पुनः क्रियया सह विरोधः भवति एवं च द्रव्येन सह विरोधः भवति इति क्रिया प्रयुक्तः विरोधः यः वर्तते स द्विविधः भवति। तत्र प्रथमः उच्यते क्रियया सह विरोधः। तो परिच्छेदातीतः सकलवचनानाम् अविषयः पुनर्जन्मन्यस्मिन् अनुभवपथं यो न गतवान् विवेकप्रध्वंसात् उपचितमहामोहगहनः विवेकप्रध्वंसात् उपचितमहामोहगहनः विकारः कोऽप्यन्तर् जडयति च तापं च कुरुते। अत्र मालती माधवं नाम यत् प्रकरणं वर्तते तत्र नायकः यः माधवः स स्वमित्रं मकरन्दं प्रति कथयति यदा स माधवः मालत्या वियुक्तः वर्तते। मालती विरह वह्नि दह्यमानः असौ माधवः मकरन्दं प्रति कथयति कि हे मित्र, कः अपि कश्चनापि
अंतः मम अंतःकरणे विकारः जातः स विकारः मां जडयति जलवत् शीतलं करोति एवं च तापयति तापं च करोति। जडयति इत्यत्र डलयोः अभेदः स्वीक्रियते, अतः जलयति जलवत् शीतलं करोति इति अर्थः पूर्वं प्रतीयते। ममान्तःकरणे कश्चन अनिर्वचनीयः विकारः वर्तते, असौ विकारः सा विकृतिः जडयति शीतलयति तापं च करोति कुरुते। स विकारः कीदृशः वर्तते तर्हि उच्यते स विकारः परिच्छेदातीतः वर्तते। परिच्छेदं सीमानम् अतीतः वर्तते, सीमातिक्रान्तः वर्तते। अस्य विकारस्य इयत्ता निर्धारयितुं न शक्यते। तो परिच्छेदम् अतीतः परिच्छेदातीतः वर्तते, निःसीमः वर्तते, सीमरहितः अयं वर्तते। किन्तु पुनश्च अयं विकारः कीदृशः इति केनापि शब्देन प्रतिपादयितुं बोधयितुं न शक्यते। सकलवचनानाम् अयं विकारः अविषयः वर्तते। पुनः ईदृशः विकारः यः कदाचिदपि मम अनुभवपथं न गतवान्, मम अनुभव विषयः न जातः, यः अनुभव विषयः अर्थः भवति स एव वचन विषयः भवति। यः येन केनचित् गोपदार्थः पूर्वं दृष्टः अनुभूतः तेनैव तस्य पदार्थस्य वर्णनं वचनैः कर्तुं शक्यते। तो पुनः जन्मनि यस्मिन् अस्मिन् जन्मनि यः अनुभवपथम् अनुभवस्य विषयतां न गतवान् प्राप्तवान्, किन्तु कीदृशः अयं वर्तते तो उपचित महामोह गहनः वर्तते। उपचितः वर्तते, वृद्धिं प्राप्तः यः वर्तते महामोहः। महांश्चासौ मोहः मोहवैचित्ये अज्ञानं, तो सकल विषयाणाम् अज्ञानं यत् वर्तते अथवा विपरीत ज्ञानम् अपि मोहः उच्यते। तो सकल विषयाणां विपरीतं यत् ज्ञानं वर्तते तेन अयं यः विकारः स गहनः भवति, अतीव सान्द्रः भवति, घनः भवति। अयं विकारः दुर्लङ्घ्यः वर्तते, लङ्घितुं न शक्यते। तो महामोहः कथम् उत्पद्यते तो विवेक प्रध्वंसात्, विवेकस्य प्रध्वंसः जातः। किम सत् वर्तते किम असत् वर्तते इति यः विवेकः वर्तते तस्य विवेकस्य प्रध्वंसात् प्रकर्षेण विनाशात् उपचितः यः वर्तते, वृद्धिं यः प्राप्तः वर्तते महान् मोहः। सकल विषयाणाम् अज्ञानम् अथवा सकल विषयाणां वैपरीत्येन यत् ज्ञानं वर्तते तेन गहनः अतीव दुर्लङ्घ्यः अशमनीयः कश्चन आन्तरिकः यः विकारः वर्तते असौ विकारः कश्चन विकारः अर्थात अयं विकारः यः वर्तते स कामजन्यः वर्तते, अनुरागः वर्तते मालविकां प्रति। अतः कामजन्यः एषः विकारः माम् अन्तर्जडयति एवं च तापं च कुरुते। अत्र यः विकारः कामजन्यः यः विकारः वर्तते सोऽपि
क्रिया अस्ति एवं विकार रूपा या क्रिया वर्तते एका क्रिया तस्याः विरोधः वर्तते कि सा क्रिया अत्र कर्तृत्वेन विवक्षिता वर्तते। विकार रूपा क्रिया कर्तृत्वेन विवक्षिता अस्ति तो कस्याः कर्तृत्वेन तर्हि शीतलीकरण क्रियायाः कर्तृत्वेन संताप क्रियायाः कर्तृत्वेन च अत्र विकार क्रिया विवक्षिता वर्तते। तर्हि एकस्यां विकार क्रियायां विरुद्धयोः शीतलीकरण संतापनयोः क्रिययोः कर्तृत्वं न संभवति। अतः विकार क्रियायाः आभ्यां द्वाभ्यां क्रियाभ्यां सह विरोधः पूर्वम् अत्र प्रतीयते। एवं विरोधः अस्ति। अयं विरोधः आपाततः प्रतीयते पर्यन्ते अयं विरोधः निवर्तते यतो हि विरहस्य एतादृशं वैचित्र्यं वर्तते। विरहस्य स्वभावः वर्तते यत् कदाचित् कश्चन पदार्थः आनन्दं जनयति, संतप्तं हृदयं शीतलयति, कदाचित् स एव एकः पदार्थः संतापयति, पीडां जनयति। एवं विरह वैचित्र्यस्य कारणता वर्तते। विरहस्य एष स्वभावः वर्तते। तो विरह स्वभाव ज्ञानात् अर्थान्तरं क्रियते यत् एषजः कामजः विकारः भवति। स कामजः विकारः कदाचित् आनन्दयति, जडयति, शीतलयति, कदाचित् च संतापयति। एवं अत्र विरोधस्य निवृत्तिः भवति। एवं क्रियया सह विरोधः परिच्छेदातीतः इत्यत्र उदाहृतः वर्तते। एवं अष्टौ विरोधालंकार प्रकाराः उदाहृताः। अवशिष्टं प्रकारद्वयं वर्तते। तद्विषये आगामिनि दिने अलंकारांतर विषयेपि च आगामिनि दिने प्रतिपादयिष्यते। अद्य एतावदेव।